तृतीयमस्तवृषभस्तरोहसेदशुक्लमतिञ्झनयन्तयोषाणः गिरिजरेहिम्बुतान्वैशस्सवद्वसायीशानासश्यवसा हन्तसूरयः यथेवनुप्रतिभो वक्त्वा आदवेभुहासन्तं मातरिष्वामताह्यते प्रयत्पितुः फलभान्नियते पर्यावक्षुरोः वीरोदोदं सूरो हतिः उभाविदस्य संविदन्वत आदित्यपिष्टो अववघ्नासतिः आदिर्मात्रोरावे सन्ध्यस्वासजलहिंसमाना प्रिया सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी सागसंहारवरः अनाङ्कुशो पाशववेतिमुद्रां कलैर्वहन्तीं कमलासनस्तां बालार्ककोटिसतिधां चैत्रम्बके हवद्धं जगदीश्वरेतां सर्वमङ्गलमाङ्गल्यशिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणमूर्तये सरस्वतीनिलये सरोजहस्ते गमनकरं शिवगन्धमालिशोभे भगवति हरिवल्लभे मनोज्ञे भद्रं करुणैर्स्वणयामदेवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गे दृष्ट्वां स्वस्तिनो विहिर्षेमदेवहितं विदायुः स्वस्ति न इन्द्रो वृद्धस्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातुः नमस्ते गणपतिः त्वमेव प्रत्यक्षं तत्त्वमसिः त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् यं लक्ष्मीयवत्ब्रह्माम् अवधातारं विष्णुं श्रीरं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सुमुखस्तेकदन्तस्तकविलोकजकरणितः लम्बोदरस्तविकटो विघ्नाशो गणाध्वः पूर्वकेतुगणाध्यक्षोपादस्तन्धो गजाननः वक्रतुण्डाशोपकर्णो हेरम्भोस्तन्दपूर्जः द्वादशैतानि नामानि पटे सुविधानभिः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्व नमो गणपतये नमः नमः एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरवरदमुक्तये नमो नमः एतद्दतर्वशेषो ज्योतिते ब्रह्मभूषाय कल्पते स सर्वविघ्नैर्निपात्यते स सर्वत्र सुखवेदते स पञ्चमहापापाः प्रमुच्यते सायमधिष्ठानो दिवसङ्कृतं पापं नाशयते प्रातरधिष्ठानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रहिन्दानो पापो भवति सर्वत्र देहानपविघ्नो भवति धर्मार्थकामो रूपम अकारो मध्यमरूपम मनस्वारस्याहंतरूपम बिंदुत्तररूपम नादसंधानं सगंभिदासन्धिः सैषा गणेश विद्यागणकर्षिः नित्यगायत्री छन्दः महागणपतिर्देवतमो गणपतये नमः एकदन्ताय वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं त्रिशूलधारणं गदं च वरदं हस्ते प्रधानं वश्चारो प्रकृतेः पुरुषात्मकम् ओम गुणत्रयातीतः अवस्थात्रयातीतः देहत्रयातीतः कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः तां योगिनाध्यायं नित्यं तं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरूं गणादेवीं पूर्वोच्चारवर्णादिस्तदनन्तरम् अनुस्मारपरगरः देहे विरसितं तारेण अवोत्तरत्ताहात् अवदक्षिणात्ताहात् अवचोर्भत्ताहात् महादरत्ताहात् सर्वतोभां वायुवान् समन्तात् त्वं भाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दः प्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोच्चार्यते सर्वं जगदिदं तत्त्वतिष्ठते सर्वं जगदिदं त्रैलयमिषति सर्वं जगदिदं त्रैसत्येते त्वं भूमिदापो नरो सर्वशेषवशिष्याय न देयं ज्योतिर्मोहाध्यासतिः समादेहान्दवते सहस्रावर्तनाद्यं यं कामपदेते तं तमहेन साधहे धनेन गणपतिमभिषञ्चते समाध्यै भवति चतुर्थामनशं जपते सविद्यावान् भवति ततर्वणवाक्यं ब्रह्मध्यापरणं विद्यानुवेदि कदाचनेते यो दूर्भां कुरैरदते सविश्रवणोपमो भवति यो राजेनेते सैषोभान् भवति समेधावान् भवति यो मोदकसहस्रेण ब्राह्मणा संधग्धाहयित्वाः सूर्यवक्तस्वेः भवति सूर्यग्रहे महानद्यो प्रतिमासनिधो आजत्वा सिद्धमन्त्रो भवति महाविघ्नाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते महाप्रत्यव्याः प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवतिः एवं वेद आपूर्णयन् लक्ष्मन्तं शुक्लं नामं संकृताय महाहस्ते
दक्षिणेन विद्वाहिस्नाद्वैको भङ्गविदेहस्तं तदेवकं तदिवात्रमोभिः सिंहासो भक्तुषु तृतीयमस्य वृषभस्य लोहसेदशुक्लमतिञ्झनयन्तयोषाणः निरियदेहिम्बुतां वैशस्य वत्मसा ईशानासशतसा हन्तसूरयः यथेवनुप्रतिभो आदवेद्वासन्तं मातरिश्वामताह्यते प्रयत्पितुः फलभान्नियते पर्याप्रक्षुतोः वीरो दोनं सूरो हतिः उभागितस्य संविदन्वत आदित्यविष्टो अववघ्नासतिः आदिन्मात्रोरावे सन्ध्यस्वासजरहिंसमाना प्रिया ज्योतिस्तदं देवं न गान्धारयन्ते एतोन्मित्रं सवावेशानं वस्वस्वराजन्दनादसामद्विषन्नः वस्त्रोषादुपकाश्यत्तवत्सा वहीयमानाः अभिधादसाजुगुरग आनो वरदक्षेणाभिसभ्येन पुंसः इन्द्रमानो वसो निर्भाग उपक्रमस्वामरदुषिता दुष्टाजनानाहम् अदाः शुष्करस्सवेदः इन्द्राः जगुरते अस्ति पाशो दुःखैर्भिः सन्त्वः अस्माभिस्तं सनिः सद्धोजुवस्तेवाघ अस्मभ्यं विश्वस्तग्रहवसैस्तमक्षोदरन्ते गणानाहम् फलभान्नियते पर्याप्रक्षुतोः वीरो दोदं सूरो हतिः उभागितस्य संविदन्वत आदित्यपिष्टो अववघ्नासतिः आदिन्मात्रोरावे सद्ध्यस्वासजरहिंसमाना प्रियावेवा अवृधे अनियत्पूर्वा अरुहत्सनः जीवो निनवसेश्वरा सोधावते जातवेदसे सुनभावसो ममराधीयतर्गहादिवेदः सरः परिशालितगर्घाणे विश्वानाविवसन्धुं दुरितादग्निः कामग्निमरणातपसाजुरन्तिं वैहोचनीं कल्पपरेजदष्टाः दुर्गां देवीनं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वां वारयानभ्यो स्वान् वस्तः विरति दुर्गाणि विश्वाः पुस्तप्रत्येवहुरानवर्धे भवादोकायतनयाविषंयोः विश्वानिनो दुर्गः जातवेधा सिन्धुं धनाबदुरितादिवर्षे अग्नेयद्विवन्मनसा गणानो अस्माकं बुद्धवितादनूराः ऋतुराजितकं सहवारमुक्तमग्निगं भुवेव परमततस्ताहात् सनः पदशालितदुर्गाणि विश्वाक्षावाः प्रमुच्यते सायमदेहानो दिवसकृतं पापं नाशयते प्रातर्देहानो रात्रे कृतं पापं नाशयते सायं प्रातः प्रहिंसानो पापो पापो भवति सर्वत्र देहानपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दतिः इदमतर्वशेषमशिष्याय न देहं चोद्यतिमोहाध्यासतिः सपापैहान्दवते सहस्रावर्तनाद्यं यं कामपदीते तं तमहेन साधहेदनेन गणपतिमभिषञ्चते समाघ्ने भवति चतुर्थामनश्यञ्चपते सविद्यावान् भवति ततर्वणवाक्यं ब्रह्मध्यापरणं विद्यानविवेदिकदाचनैते यो दूर्भां कुरेरजते सवैश्रवणोपवो भवति यो राचेदेते शेषोभान् भवति समेधावान् भवति यो मोदिकसहस्रैर्यजते स्वाञ्चितपरमवाप्नोति स्वाध्यसमिद्भिरेतिः स सर्वं लभते स सर्वं लभते अस्तो ब्राह्मणा सम्यग्राहयित्वा सूर्यवर्तस्वीः भवति सूर्यग्रहे महानद्यो प्रतिमासन्निधो आजप्रासिद्धमन्त्रो भवति महाविज्ञानत्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते महावृत्तव्यात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवतिः एवं वेद आतो न इन्द्रक्षणम् बृहस्पतिप्रसूतास्तारो वञ्चन्त्वगम्हासः ॐ यास्फलनेभ्य वरा अपुष्पजास्तपुष्पिणीः बृहस्पतिप्रसूतास्तारो वञ्चन्त्वगम्हासः हरिहरपुत्रय्यप्पस्वामी देवताभ्यो नमः अभोदकः शक्करस्नानां समर्पयामि ತಗೊಳ್ಳಿ ಸರ್ ವಿಡಿಯೋ ಅಷ್ಟೇ ತಗೊಳ್ತೀನಿ
सुरभिनोमकाकरत्पणः आयोगं शेतार्जितः गतः तदिक्रावण्यो अकारशं विष्णोर्श्वस्सवाजिनः सुरभिनोमकाकरत्पणः आयोगं शेतार्जितः तद्धास्तपजाभिः ॐ तदिक्रावण्यो अकारशं विष्णोर्श्वस्सवाजिनः सुरभिनोमकाकरत्पणः आयोगं शेतार्जितः तद्धास्तपजाभिः हरिहरपुत्रय्यप्पस्वादिवतां गौरवः हरिस्नाहां समर्पयामि राजदूरः वृद्धस्तद्भान्तशङ्क प्रविदितमातापितान्नाकुरुन्दैः लक्ष्मीकान्तस्समन्ततो वितरयन्नैवेशुस्तेषमं पश्चादुत्तमवक्तधूरतरतोपास्तं रसोजोष्टमः यद्रोषोत्करदक्षरे शकुन्तलतां ज्योतिः कान्ते स्फुरत् तद्योतोपमविस्फुलिङ्गवसुजः ब्रह्मेषु चक्रोत्कराः अहं रुद्रः बिल्वसो विस्तरामि हवादित्येव विश्वदैवैः अहं निद्राः वरणो भावी वर्णहरेन्द्रार्य हरिहरपुत्राय विद्महे शबरिमलेवासाय धीमहि तन्नो अय्यप्पस्वामिः प्रचोदयात् आयुषनां भवति लोकं मायिकं वेद आयुधनां भवति आयुधनां भवति आयुधनां भवति आयुधनां भवति लोकं मायिकं वेद आयुधनां भवति आयुधनां भवति अश्वरायीतबोधायी धनधाय महाबले धनं देवतां देवी सर्वकामाक्ष देहिने पद्धारणे पद्मे पद्मपत्रे पद्मप्रिय पद्मगणाकाशे विश्वप्रिये विष्णुमनोन्पूधे तत्पादबद्धं मयि सन्निधत्वः पुत्रः पौत्रः धनं धान्यन्मस्त्वश्वाभिर्गं किशानं भवति माता आयुष्मन्तं करोतु मां धनमध्यधनं वायुर्धनं सोचोधनं वसुतो धनमिन्द्रो बृहस्पतिवर्णं धनमस्तु ते वैदते सौभं शिवसौभं शिवदुरुत्राः सोमं धनस्य सोमिनो भवत्यजा सोमिनिहिरक्रोधोनकवासर्गं नलो भोनाक्षुधामतिः भवन्ति गतपुण्यानाः अत्तानाहां श्रीसोहिष्टं जपेसुतः वर्षन्तते विवाहयोः अभ्रस्तविषः रोहामि सर्ववेदान्यवः तन्मद्दिशोदहि आशापद्मावनस्नाविफलपरिषदे स्वरूपं जकारः पूर्वरूपम् अकारो मध्यमरूपं मनस्वारस्याहन्तरूपं बिन्दुत्तररूपं नादसन्धानं सकं विदासन्धिः सैषा गणेशविद्यागणकर्षिः सन्तः महागणपतर्देवतमों गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं प्रपञ्चवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्भोदरं शुक्लकर्णकं रक्तवासकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूरितं भक्तप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी सापसन्धावसर्वरः अनाङ्कुशोपाशववेतिमुद्रां तरेवहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां चैत्रम्बके हवद्धं विगतिष्वरेतां सर्वमङ्गलमाङ्गल्यशिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवे नारायणमोस्तुते सरस्वतीनिलये सरोजहस्ते कमलकरं शिवगन्धमालिकोटे भगवति हरिवल्लभे मनोज्ञे तदिक्रावण्यो अकारशं विष्णोर्श्वस्सवाजिनः सुरभिनोमकाकरत्पणः आयोगं शेतार्चितः तद्धास्तपजाभिः ॐ तदिक्रावण्यो अकारशं विष्णोर्श्वस्सवाजिनः सुरभिनोमकाकरत्पणः आयोगं शेतार्चितः तद्धास्तपजाभिः हरिहरपुत्रय्यप्पस्वादिवतां गौरवः हरिस्नाहां समर्पयामि
फलदेव्या परा पुष्पयास्तपुष्पणैः बृहस्पतिप्रभूतास्तावपञ्चन्तगम्भासः भूषणाय विद्महे भूमुख्याय धीमहि तन्नो शाः प्रचोदयात् हरिहरपुत्राय विद्महे शबरिमलेवासाय धीमहि तन्नो अय्यप्पस्वामी प्रचोदयात् पुत्रय्यप्पस्वामी देवताभ्यो नमः अभोदकः शक्करस्नाधां समर्पयामि ತಗೊಳ್ಳಿ ಬಾ पुत्रय्यप्पस्वामी देवताभ्यो नमः अभोदकः शक्करस्नाधां समर्पयामि ತಗೊಳ್ಳಿ ಬಾ फलदेव्या परा पुष्पयास्तपुष्पणैः बृहस्पतिप्रभूतास्तावपञ्चन्तगम्भासः भूषणाय विद्महे भूमुख्याय धीमहि तन्नो शाः प्रचोदयात् हरिहरपुत्राय विद्महे शबरिमलेवासाय धीमहि तन्नो अय्यप्पस्वामी प्रचोदयात् अधिक्रावण्यो अकारशं विष्णो विश्वस्समादिनः सुरतिनोमुकाकरक्ष्मणः आयोगं श्रीतार्चितः तद्धास्तपजामि ॐ तदिक्रावण्यो अकारशं विष्णो विश्वस्समादिनः सुरतिनोमुकाकरक्ष्मणः आयोगं श्रीतार्चितः तद्धास्तपजामि हरिहरपुत्रय्यप्पस्वामिवताभ्यो नमः अधिस्नानां समर्पयामि ब्राह्मणासंहग्राहयित्वाः सूर्यवक्तस्वेहे भवति सूर्यग्रहे महालब्धो प्रतिमासमिधो आजत्मासिद्धमन्त्रो भवति महाविघ्नाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते महाप्रत्यव्याः प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवतिः एवं वेद आपूनयन् लक्ष्मणं शुक्लं नामं संकृताय महाहस्तिदक्षिणेन विद्वान् नार्वैपूर्णं कविदेहस्तं तदेवकं प्रतिमात्तमोभिः अवोत्तरप्राहात् अवदक्षिणाप्राहात् अवचोर्पप्राहात् महादरप्राहात् सर्वतोभाग्वायुवान् समन्तात् त्वं भाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दहर्तेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठते सर्वं जगदिदं वैरयमिष्यति सर्वं जगदिदं वै सत्येते त्वं भो विरामो नरो एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरवरदमुक्तये नमो नमः एतद्गतर्वशेषो योदेते ब्रह्मभूषाय कल्पते स सर्वविघ्नैर्निपात्यते स सर्वत्र सुखवेदते स पञ्चमहापापाः प्रमुच्यते सायमदेहानो दिवसङ्कृतं पापं नाशयते प्रातर्देहानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रहिन्दानो पापो भवति सर्वत्र देहानपविघ्नो भवति धर्मार्थकामो शिवाय सोधावते जातवेदसे सुनभामसो वमराधीयतनिदहादिवेदः सनः परिशालितदुर्घाणैम्बरितादग्निः आमग्निवर्णातपसादलन्त्यं वैरोचनीं कर्मपरे दुर्घां देवीकं शरणमहं प्रपद्ये सुदर्शरसे नमः अग्ने त्वां पालयानस्तः विरतिदुर्घाणि विश्वाः पुस्तप्रत्वे बहुलानवर्गे भवालोकायतनयाय संयोः विश्वानिनो दुर्गः अकारो मध्यमरूपं मनस्पारस्याहङ्करूपं बिन्दुरुत्तररूपं नादसन्धानं
सकंहितासिन्धिः सैषा गणेशविद्यागणकर्षिः नित्यगायत्री छन्दः महागणपतिर्देवतमो गङ्गापतये नमः एकरं चाविद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारणं गृहं च वरदं हस्ते दध्नानं वोष्यामो प्रकृतेः पुरुषात्मकम् स्कन्दं देवं न गान्धारयन्ते एतो निद्रं सवावेशानं वस्त्रस्वराचन्दनादसामद्विषन्नः वस्त्रोषादुरकाश्यत्रवत्सावहीयमानाहम् अभिरादसाधिपुरन आनो वरदक्षेणाभिसम्भेन पुंसः इन्द्रमानो वसो निर्भाग उपक्रमस्वामरदुषिता दृष्टाजनानाहम् अदाः शुष्करस्सवेदः इन्द्राः जमुदते अस्ति पाशौ दुःखैर्भिः सन्त्वः अस्माभिस्तं सनिः सद्भोद्वस्तेवाः अस्मभ्यं विश्वस्तग्रहवसेस्तमक्षोदरन्ते गणानाहम् त्वं गुणत्रयातीतः अवस्थात्रयातीतः देहत्रयातीतः कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः तां योगिनोऽध्यायन्त नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरूम् गणादीः पूर्वोच्चारवर्णादिस्तदनन्तरम् अनुस्मारपरगरः देहे विरसितं कालेन हरुद्धे भद्रं करुणैर्सोणियावदेवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्घे दृष्टवां स्वस्तिनो विहिरशैवदेवहितं विराजुः स्वस्ति न इन्द्रो वृद्धस्तवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातुः नं नमस्ते गणपतिः त्वमेव प्रत्यक्षं तत्त्वमसिः त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् यं लक्ष्मीयवत्ब्रह्माम् अवधातारं सर्वशेषवशिष्याय न देहं चोगिरिमोहाध्यासतिः समादेहान्दवते सहस्रावर्तनाद्यं यं कामपदेपेतं तमहेनासादहे धनेन गणपतिमभिषञ्चते समाग्ने भवति चतुर्थामनशञ्चपते सविद्यावान् भवति तदर्वणवाक्यं ब्रह्मध्यापरणं विद्यानुर्वेदि कदाचनेते यो दुर्गां कुरैरजते सवैश्रवणोपमो भवते यो राजेनेते सैषोमान् भवते समेधावान् भवते यो मोदकसहस्रेण संभवतनं ध्यासे सर्वविघ्नोपशान्तः वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सुमुखस्तेनकं हस्तकविलोकचकरणिकः लम्बोदरस्तविकटो विघ्नाशोकनात्मः पूर्वकेतुकणाध्यक्षोपादस्तन्ध्योगचारणः वक्रतुण्डाशोपकर्णो हेरम्भोस्तन्दपूर्णः द्वादशैतानि नामानि पठेसुविधानभिः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्व